अमृत्युः सर्वदृक्सिंहस्सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषसृग् वाचस्पतिरुधारधीः अग्रणीर्ग्रामिणी श्रीमान्यायोनीता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवर्तको वह्निर् अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतस्साधुर्जहनुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थस्सिद्धसङ्कल्पस्सिद्धिदस्सिद्धिसाधनः वृषाही वृषभो विष्णुवृषपर्वा व्रश वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिपिविष्टः प्रकाशनः ओजस्तेजोधितिधरः प्रकाशात्मा प्रतापनः हृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करादितिः अमृतांशुद्भवो भानुशशशबिन्दुस्सुरेश्वरः औषधै जगतः सेतुः सत्यधर्मा पराक्रमः भूतभव्ये भवन्नातः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैक मायो महाशनः अदृश्यो व्यक्तिरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टश्चिखण्डीनहुषो व्रशः क्रोधहाक्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदोवासुवानुजः अपानिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धस्कन्धरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मि पद्मिनिभेक्षणः पद्मिनाभोरविन्दाक्षः पद्मगर्भः शरीर्भृ महर्धिवृद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशर्भो भीमः समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीपां विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानुमिताशनः उद्भवा शोभिणो देवः श्रीगर्भः परमेश्वरः कर्णं कारिणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परर्दिपरमस्पष्टस्तुष्टः पुष्टशुभेक्षणः रामो विरामो विरजो मारिगोनेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुतः मः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुदोक्षजः ऋतुस्सुदर्शनकालः परमेश्वरी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रिशमः श्यामः समीहनाः